अथ तृतीयोऽध्यायः। श्रीशुक उवाच अथ सर्वज्ञोपेतः कालः परमशोभनः यर्ह्येवाचनजन् वर्क्षं शान्तर्क्षग्रहतारकं दिशः प्रसेदुर्गगनं निर्मलोऽडुगणोदयं महीमङ्गलभूयिष्ठपुरग्रामव्रजाकरा नद्यः प्रसन्नसलिलाः क्रदा जलरुहश्रियः द्विजालिकुलसन्नादस्तवका वनराजयः ववौ वायुपुरुसुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्धता मनां स्यासन् प्रसन्नानि साधूनाम् असुरद्रुहां जायमाने जने तस्मिन्ने दुर्दुन्दुभजो दिवि जगुः किन्नरगन्धर्वास्तुष्टुः सिद्धचारणाः विद्याधर्यश्च नृतुः अप्सरोभिः समन्तदा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधराः जगर्जुरनुसागरम् निशीते तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद्यथा प्राच्यां दिशीन्दुरिव पुष्कलः निशीते तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद्यथा प्राच्यां दिशीन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजे क्षणं चतुर्भुजं शङ्खगदार्युधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं तमद्भुतं बालकमम्बुजे क्षणं चतुर्भुजं शङ्खगदार्युधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महार्ह वैदूर्य किरीटकुण्डल द्विषा परिष्वक्तसहस्रकुन्तलम् उद्दाम काञ्चन गद कंकणादिभिः विरोचमानं वसुदेव ऐक्षता महार्ह वैदूर्य किरीटकुण्डल द्विषा परिष्वक्तसहस्रकुन्तलम् उद्दाम काञ्चन गद कंकणादिभिः विरोचमानं वसुदेव ऐक्षता। ओम श्री कृष्णाय नमः।